अथ श्री शैलपुत्री स्तोत्रम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं
शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्या महेश्वरी। हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत। फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां। वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां। वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां। प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां। रत्नाकिरीटां नानालङ्कारभूषितां। प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां। कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरतारिणीं। धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान्। सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं। मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्या महेश्वरी। हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत। फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां। वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां। वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां। प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां। रत्नाकिरीटां नानालङ्कारभूषितां। प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां। कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरतारिणीं।
धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत। फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां। प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां। कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत। फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां
रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै नमस्तस्यै
नमस्तस्यै नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे
सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्
ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी
शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्या महेश्वरी। हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत। फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां। पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां। प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां। कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्या महेश्वरी। हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत। फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां। पटाम्बरपरिधानां
रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै नमस्तस्यै
नमस्तस्यै नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे
सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्
ओंकारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगंकुचां कमनीयां लावण्यां स्नेमुखी क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणीं धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा